श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे चतुस्सप्ततितमः सर्गः। तौ कबन्धेन तं मार्गं पम्पाया दर्शितं वने आतस्थतुर्दिशं गृह्य प्रतीचीं नृवरात्मजौ। तौ शैलेष्वाचितानेतान् क्षौद्रकल्पफलान् द्रुमान् वीक्षन्तौ जग्मतुर्द्रष्टुं सुग्रीवं रामलक्ष्मणौ। कृत्वा च शैलपृष्ठे तु तौ वासं रामलक्ष्मणौ पम्पायाः पश्चिमं तीरं राघवा उपतस्थतुः। तौ पुष्करिण्याः पम्पायाः तीरमासाद्य पश्चिमम् अपश्यतां ततस्तत्र शबर्या रम्यमाश्रमम्। तौ तमाश्रममासाद्य द्रुमैर्बहुभिरावृतं सुरम्यमभिवीक्षन्तौ शबरीमभ्युपेयतुः। तौ च दृष्ट्वा तदा सिद्धाः समुत्थाय कृताञ्जलिः रामस्य पादौ जग्राह लक्ष्मणस्य च धीमतः। पाद्यमाचमनीयञ्च सर्वं प्रादाद्यथाविधि तामुवाच ततो रामः श्रमणीं संसितौ व्रताम्। कच्चित्ते निर्जिता विघ्नाः कच्चित्ते वर्धते तपः कच्चित्ते नियतः क्रोधः आहारश्च तपोधने। कच्चित्ते नियमाः प्राप्ताः कच्चित्ते मनसः सुखम् कच्चित्ते गुरुशुश्रूषा सफला चारुभाषिणी। रामेण तापसी पृष्टा सा सिद्धा सिद्धसम्मता शशंस शबरी वृद्धा रामाय प्रत्यवस्थिता। अद्य प्राप्ता तपःसिद्धिः तव सन्दर्शनान्मया अद्य मे सफलं तप्तं गुरवश्च सुपूजिताः। अद्य मे सफलं जन्म स्वर्गश्चैव भविष्यति त्वयि देववरे राम पूजिते पुरुषर्षभा। चक्षुषा तव सौम्येन पूतास्मि रघुनन्दन गमिष्याम्यक्षयान् लोकान् त्वत्प्रसादादरिन्दमा। चित्रकूटं त्वयि प्राप्ते विमानैरतुलप्रभैः इतस्ते दिवमारूढाः यानहं पर्यचारिषम्। तैश्चाहमुक्ता धर्मज्ञैः महाभागैर्महर्षिभिः आगमिष्यति ते रामः सुपुण्यमिममाश्रमम् स ते प्रतिग्रहीतव्यः सौमित्रिसहितोऽतिथिः तं च दृष्ट्वा वरान् लोकान्
अक्षयान् त्वं गमिष्यसि। मया तु विविधं वन्यं सञ्चितं पुरुषर्षभ, तवार्थे पुरुषौ व्याघ्र पम्पायास्तीरसम्भवम्। एवमुक्तः स धर्मात्मा शबर्याशबरीमिदम्, राघवः प्राह विज्ञाने तां नित्यमबहिष्कृताम्। दनोः सकाशात्तत्त्वेन प्रभावं ते महात्मनः, श्रुतं प्रत्यक्षमिच्छामि संद्रष्टुं यदि मन्यसे। एतत्तु वचनं श्रुत्वा रामवक्त्राद्विनिश्रुतं, शबरी दर्शयामास तावुभौ तद्वनं महत्। पश्य मेघघनप्रख्यं मृगपक्षिसमाकुलं, मतङ्गवनमित्येव विश्रुतं रघुनन्दन। इह ते भावितात्मानः गुरवो मे महाद्युते, जुहवाञ्चक्रिरे तीर्थं मन्त्रवन्मन्त्रपूजितम्। इयं प्रत्यक्स्थली वेदिः यत्र ते मे सुसत्कृताः, पुष्पोपहारं कुर्वन्ति श्रमादुद्वेपिभिः करैः। तेषां तपः प्रभावेण पश्याद्यापि रघूद्वः, द्योतयन्ति दिशः सर्वाः श्रिया वेद्योतुलप्रभाः। अशक्नुवद्भिः तैर्गन्तुम् उपवासश्रमालसैः, चिन्तितेभ्यागतान् पश्य सहितान् सप्तसागरान्। कृताभिषेकैः तैर्न्यस्ताः वल्कलाः पादपेष्विह, अद्यापि नावशुष्यन्ति प्रदेशे रघुनन्दन। देवकार्याणि कुर्वद्भिः यानीमानि कृतानि वै, पुष्पैः कुवलयैः सार्धं म्लानत्वं नोपयान्ति वै। कृत्स्नं वनमिदं दृष्टं श्रोतव्यं च श्रुतं त्वया, तदिच्छाम्यभ्यनुज्ञाता त्यक्तुमेतत्कळेबरम्। तेषामिच्छाम्यहं गन्तुं समीपं भावितात्मनां, मुनीनामाश्रमो येषाम् अहं च परिचारिणी। धर्मिष्ठं तु वचः श्रुत्वा राघवः सह लक्ष्मणः, प्रहर्षमतुलं लेभे आश्चर्यमिति तत्त्वतः। तामुवाच ततो रामः श्रमणीं संसितव्रताम्, अर्चितोऽहं त्वया भक्त्या गच्छ कामं यथा सुखम्। इत्युक्ता जटिला वृद्धा क्षीरकृष्णाजिनाम्बरा, तस्मिन् मुहूर्ते शबरी देहं जीर्णं जिहासति। अनुज्ञाता तु रामेण
हृत्वात्मानं हुताशने ज्वलत्पावकसङ्काशा स्वर्गमेव जगामसा दिव्याभरणसंयुक्ता दिव्यमाल्यानुलेपना दिव्याम्बरधरा तत्र बभूव प्रियदर्शना विराजयन्ती तं देशं विद्युत्सौदामिनी यथा यत्र ते सुकृतात्मानः विहरन्ति महर्षयः तत्पुण्यं शबरीस्थानं जगामात्मसमाधिना इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 74तमः सर्गः।